नमस्तेस्तु महामाये स्त्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मिस्तु नमस्ते गरुडारुढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मि नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करिणी सर्वदुःखहरे देवि महालक्ष्मि नमोस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवि महालक्ष्मि नमोऽस्तु ते आद्यन्तरहिते देवी आद्यशक्तिमहेश्वरी योगजयोगसम्भूते महालक्ष्मी नमोऽस्तु ते स्थूलसूक्ष्ममहारोद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मी नमोऽस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशि जगन्मात महालक्ष्मी नमोऽस्तु ते श्वेताम्बरधरे देवि नानालङ्कारभूषिते जगत्थिते जगन्मात् महालक्ष्मी नमोऽस्तु ते महालक्ष्मष्टकं स्तोत्रं यः पटेर्भक्तिमान्नर सर्वसिद्धिम् आप्नोति राज्यं प्राप्नोति सर्वदा पठे नित्यं महापापविनाशनम् द्विकालं यः पठे नित्यं धनधान्यसमन्वितः त्रिकालं यः पटे नित्यं महाशत्वविनाशनम् महालक्ष्मी भवे नित्यं शुभा